वीरः हनूमान् शत्रुशेषनिर्मूलनम् तपः परित्यज्य आकाशमार्गेण अयोध्याम् उद्दिश्य प्रस्थितः हनूमान् मध्ये मार्गं वाल्मीकेः आश्रमे अवतीर्णः। वाल्मीकिमहामुनिं नमस्कृत्य, मुनिवर्य, रामस्य जीवने कथम् एवं प्रवृत्तम् इति पृष्टवान्। तदा वाल्मीकिः मन्दहासपूर्वकम् उक्तवान्, आञ्जनेय, वाराङ्गना इव नृपनीतिः अनेकरूपा इति वचनं श्रुतं खलु भवता। राज्यपालनम् अतिकठोरं, प्रजानाम् अभिप्रायं पुरस्कृत्य अनिच्छता अपि राज्ञा बहूनि कार्याणि करणीयानि भवन्ति। शम्बुकवधः, सीतापरित्यागः इत्यादीनि अत्र उदाहरणानि। सीता न परित्यक्ता चेत् किम् अभविष्यत् इति सन्देहः अस्माकं मनसि उत्पद्येत। महात्मनः चरित्रं जीवने परमश्रेष्ठं भावयिष्यन्ति। ते प्राणान् त्यक्तुम् अपि सिद्धाः भवन्ति, किन्तु कदापि अपवादं न सहन्ते। एवं स्थिते अपवादनिवारणार्थं रामः सीतां परित्यक्तवान् इत्यत्र किम् आश्चर्यम्। रामेण सीता परित्यक्ता इत्यस्य तात्पर्यं रामः सीतायां प्रीतिमान् न आसीत् इति न। प्राणसमाम् अपि परित्यक्तवतः रामस्य परमोत्कृष्टतां प्रदर्शयति एषा घटना। सर्वं विधिविलसितम् इति। सीता यत्र वसति स्म तं कुटीरं, यं वृक्षं लक्ष्यीकृत्य लवकुशौ बाणप्रयोगं कुरुतः स्म तं वृक्षम्, अन्यानि स्थलानि च हनूमान् श्रद्धया दृष्टवान्। सीता यत्र सञ्चारं कृतवती तां भूमिं भक्त्या नमस्कृत्य मृत्तिकां ललाटे शिरसि च धृतवान्। अनन्तरम् आकाशमार्गेण आगत्य सः अयोध्यां प्राप्य राजभवनस्य पुरतः स्थिते उद्याने अवतीर्णः। तत्र लवकुशौ धनुर्विद्यायाः अभ्यासं कुर्वन्तौ आस्ताम्। तयोः पुरतः बाणैः निर्मितम् एकस्तम्भात्मकं भवनम् आसीत्। अदृष्टपूर्वं हनूमन्तं दृष्ट्वा लवकुशौ नेत्रसङ्केतेन भावविनिमयं कृत्वा युगपत् बाणप्रयोगम् आरब्धवन्तौ। एवं बाणप्रयोगेण तौ हनूमन्तं परितः बाणैः वृत्तिं निर्मितवन्तौ। आये मायाविन्, कः भवान् इति कोपमिश्रितस्वरेण पृष्टवान् लवः। तौ महता आनन्देन कुतूहलेन च पश्यन् हनूमान् उक्तवान्, अहं हनूमान्, रामं द्रष्टुम् आगतवान् अस्मि इति। भवान् एव हनूमान् इत्यत्र कथं विश्वासः करणीयः? गदादीनां ग्रहणात् भासते यत् भवान् कश्चन मायावी स्यात् इति। मारीचस्य बन्धुः वा भवान् इति वदन् लवः धनुषि बाणं योजितवान्। यावत् भवान् आत्मनः आञ्जनेयत्वं न प्रमाणीकरोति तावत् इतः पदमात्रम् अपि चलितुं नार्हति इति दृढस्वरेण उक्तवान् कुशः। हनूमान् प्रतापशाली इति श्रूयते। एवं तर्हि स्वप्रतापं प्रथमं दर्शयतु, येन भवतः हनूमत्वम् अस्माभिः ज्ञायेत इति उक्तवान् लवः। हनूमान् पर्वताकारं प्राप्य लवकुशौ उन्नीय स्कन्धयोः उपवेश्य आकाशमार्गम् आश्रित्य अयोध्यां परितः सरयूं परितः च परिक्रमणं कृतवान्। ततः लवकुशौ अवतार्य नक्षत्रलोकं स्पृशन् विश्वरूपं दर्शितवान्, यच्च रूपं पूर्वं सीतायै दर्शितम् आसीत्। ततः पुच्छं दीर्घीकृत्य तेन दुर्गं निर्मितवान्। ततः लवकुशौ भुजयोः उपरि आरोप्य, पूर्वं महिरावणसंहारानन्तरं मया रामलक्ष्मणौ एवम् एव आनीतौ इति वदन् दुर्गभित्तेः उपरि सञ्चारं कृतवान्। तदा लवः कुशश्च, आञ्जनेयवर्य, भवतः प्रतापं द्रष्टुम् इच्छन्तौ आवां तथा अभिनीतवन्तौ।
आवयोः औद्धत्यं क्षाम्यतु कृपया इति मन्दहासपूर्वकं वदन्तौ क्षमां प्रार्थितवन्तौ। भवतोः अपेक्षां जानन् अहमपि सर्वं दर्शितवान् इति हनुमान् अपि हसन् उक्तवान्। ततः लवः कुशश्च हनूमतः एकैकं हस्तं गृहीत्वा सन्तोषेण तं रामसमीपं नीतवन्तौ। हनूमतः दर्शनात् रामस्य नेत्राभ्याम् अश्रूणि आगतानि। दुःखकारणतः अवरुद्धकण्ठः सः किमपि वक्तुं न शक्तवान्। तदा हनुमान् रामं विनयेन नमस्कृत्य प्रभो, पामरः इव भवान् अपि अश्रूणि श्रावयति खलु? किम् एतत्? राज्यपालनं नाम कष्टकाकीर्णः मार्गः इति भवान् जानाति एव। राज्ञा सर्वविधत्यागाः अपि करणीयाः भवन्ति। अन्यच्च वयं सर्वे दैवेच्छानुगुणं व्यवहरामः खलु। भवता यद्यत् क्रियते तत् महता उद्देशेन क्रियते। पामराः केचन भवतः व्यवहारस्य औचित्यम् अवगन्तुं न शक्नुयुः। किं तेन? इत्येवं वदन् रामस्य सान्त्वनं कृतवान्। तदा रामः दीर्घं निश्वस्य, आञ्जनेय, भवतः दर्शनात् वचनानां श्रवणात् च मम उद्वेगः किञ्चिदिव उपशान्तः। सीतावियोगाग्निः मां दहति। तत्रापि यदि यागविधिः निर्विघ्नं न परिसमाप्येत तर्हि मम जीवनं निष्फलं स्यात्। यागाश्वः इदानीं मणिपुरदिशि गच्छन् अस्ति इति वार्ता श्रुता मया। इतः परम् अश्वरक्षणभारः भवतः उपरि निक्षिप्यते मया। अतः एव भवन्तम् अहम् आनायितवान्। मम त्रयः सहोदराः अश्वम् अनुसृत्य गताः सन्ति। भवान् तान् अनुसरतु इति उक्तवान्। एताम् आज्ञां शिरसा वहन् हनूमान् रामस्य अनुज्ञां प्राप्य गदां स्कन्धे आरोप्य ततः निर्गत्य आकाशमार्गम् आश्रितवान्। हनूमान् यदा आकाशमार्गेण गच्छन् आसीत् तदा केकारण्ये केनचित् राक्षसेन सह उपविश्य सुरापानं कुर्वती विजयगानमग्ना नृत्यन्ती काश्चित् राक्षसी तेन दृष्टा। का एषा इति चिन्तयन् हनूमान् सूक्ष्मरूपं धृत्वा समीपस्थस्य वृक्षस्य उपरि उपविष्टवान्। अल्पे एव काले तयोः सुरापानं गानं नृत्यं च समाप्तम्। तौ वृक्षस्य अधः उपविश्य वार्तालापे मग्नौ जातौ। हनूमान् जागरूकतया तयोः सम्भाषणं श्रुतवान्। शत्रुशेषः न स्यात् इति प्राज्ञाः वदन्ति। रामः एतत् न जानाति। शत्रुशेषभूतौ आवाम् अस्माकं सहोदराणाम् इच्छां पूरितवन्तौ। करालकण्ठ, तस्मिन् दिने भवान् रजकवेषं प्राप्य स्वकीयेन करालेन कण्ठेन बहु सम्यक् आक्रोशनं कृतवान्। गर्दभस्य कण्ठध्वनिम् अपि अतिशेते स्म भवतः ध्वनिः इति उक्तवती राक्षसी। शूर्पणखे, भवती अपि तथैव रजकपत्नी इव अभिनयन्त्या भवत्या सम्यक् एव व्यवहृतम्। भवत्याः व्यवहारं दृष्ट्वा पिशाची अपि लज्जाम् अनुभूतवती स्यात् इति प्रशंसावचनानि उक्तवान् राक्षसः। करालकण्ठः शतकण्ठस्य रावणस्य सहोदरः। रणरङ्गात् कथमपि आत्मानं संरक्ष्य सः प्रतीकारसाधनेच्छया अयोध्यां गत्वा रजकः इव व्यवहृतवान् आसीत्। रावणस्य सहोदरी शूर्पणखा जीवति स्म। कदाचित् काकतालीयन्यायेन सा अपि प्रतीकारसाधनार्थं रजकपत्नीवेषं प्राप्तवती आसीत्। उभौ अपि बुभुक्षया पीडितौ सन्तौ मानवस्य ग्रहणार्थम् अयोध्यायाम् अटतः स्म। एवम् अटन्तौ तौ परस्परम् अभिमुखम् आगतवन्तौ। मानवरूपा शूर्पणखा
हावभावादिभिः कटाक्षपातैः च कराळकण्ठम् एकान्तप्रदेशं नीतवती। जनरहितप्रदेशः यदा प्राप्यते तदा एषा खादनीया इति निश्चित्य मानवरूपः कराळकण्ठः तस्याम् अनुरक्तिम् अभिनयन् ताम् अनुसृतवान् आसीत्। जनरहिते प्रदेशे शूर्पणखा राक्षसरूपं प्राप्य तं खादितुं मुखम् उद्घाटितवती। भवती अपि राक्षसकुलीया वा इति पृच्छन् करालकण्ठः अपि राक्षसरूपं धृतवान्। अनन्तरं तौ परस्परं समालोच्य पुनरपि रजकदम्पतीवेषं धृत्वा जनसहिते मार्गे कलहम् अभिनीय रामं सम्यक् निन्दित्वा अरण्यं प्रत्यागतवन्तौ आस्ताम्। सः हनुमान् पर्वते तिष्ठन् नासिकां गृहीत्वा तपः आचरति इति तु अस्माकं परमसौभाग्यम् इति सन्तोषेण उक्तवान् कराळकण्ठः। अये तस्य हनुमतः नाम मा उच्चारयतु पुनः, तन्नामश्रवणात् मम कोपः वर्धते इति उक्तवती शूर्पणखा। कोपः वर्धते उत भीतिः इति हसन् पृष्टवान् कराळकण्ठः। अग्रजेन मदर्थं निर्मितं स्वर्णभवनं नाशितवान् अस्ति सः कपिः। कपिस्मरणात् दर्शनात् वा मम भीतिः कथं स्यात्, मम तु तस्मिन् उग्रः क्रोधः इति वदन्ती शूर्पणखा लङ्कादहनं स्मरन्ती स्वपृष्ठं मन्दं स्पृष्टवती। लङ्कादहनसमये यदा भवनानि दग्धानि तदा अट्टाधारिकायाः पतनात् शूर्पणखायाः पृष्ठभागः दग्धः आसीत्। तदा उत्पन्नः किणः इतोपि स्फुटं दृश्यते स्म। तं किणं पश्यन् कराळकण्ठः आहो, स च किणः इतोपि न अपगतः वा? अस्तु तावत्। स्वर्णभवनं नष्टं चेदपि भवनस्मारकः किणः तु अस्ति एव इति हसन् उक्तवान्। अलम् उपहासेन प्राचीनम् अपमानस्मृतिं मा उद्बोधयतु। सः दुष्टः हनुमान् एव एतस्य सर्वस्य कारणम् इति उक्तवती शूर्पणखा। सत्यम् एतत्। तस्य दुष्टस्य स्मरणं मयि अपि कोपं जनयति। लङ्कानाशस्य हेतुः सः एव इति उक्तवान् कराळकण्ठः। किम् इदानीं कोपप्रदर्शनेन? रणरङ्गे तु तं मारयितुं न शक्तवान् भवान्। प्रत्युत ततः प्रहारं प्राप्य रणरङ्गात् पलाय्य आगतवान्। अपूर्वा प्रतीकाररीतिः भवतः इति उक्तवती शूर्पणखा। तदानीं पलायितवान् स्याम्, किन्तु प्रतीकारः इदानीं साधितः एव। अन्यच्च तदानीम् अहं पलायितः इत्यतः इदानीं सुन्दरी राक्षसी भवती प्राप्ता मया इति उक्तवान् कराळकण्ठः। इतः परम् आवाम् इतः सुदूरं प्रदेशं गत्वा सुखेन जीवनं यापयाव इति उक्तवती शूर्पणखा। तथा गमनात् पूर्वम् अन्यत् कार्यं करणीयम् अस्ति। रामस्य यागाश्वः ग्रहणीयः आवाभ्याम् इति उक्तवान् कराळकण्ठः। अहो, उत्तमा सूचना। तम् अश्वं गृहीत्वा तस्य उपरि उपविश्य प्रयाणं करवाव इति उक्तवती शूर्पणखा। प्रथमं ग्रहणम् अनन्तरं प्रयाणस्य विचारः इति उक्तवान् कराळकण्ठः। अये अलम् अविवेकेन, अहं यत् वदामि तद् भवेत् एव। यदि भवान् विरोधं कुर्यात् तर्हि घोरः परिणामः सम्मुखीकरणीयः भवेत् भवता। तस्य वराकस्य लक्ष्मणस्य कारणतः मम नासिका कर्णौ च नष्टाः स्युः नाम, किन्तु मम नखानाम् उग्रता तु तीक्ष्णा अस्ति एव। अतः अनालोच्य किमपि मा वदतु भवान् इति उक्तवती शूर्पणखा। स च अश्वः मारणीयः आवाभ्याम् इति उक्तवान् कराळकण्ठः। किमर्थं मारणीयः सः? तेन किं वा अपकृतम् इति पृष्टवती शूर्पणखा। अश्वेन किमपि न अपकृतम्, किन्तु रामेण बहुधा पीडा दत्ता खलु, तदर्थम् एषः क्रमः
यागाश्वः नष्टः चेत् रामस्य यागः अपूर्णः भविष्यति। सीतावियोगतप्तः रामः एतया घटनया मृतप्रायः भवेत्। अतः अश्वः मारणीयः इति उक्तं मया इति उक्तवान् कराळकण्ठः। एवं वा, तर्हि अश्वम् अवश्यं मारयाम। अश्वस्य शिरसः मांसं परमरुचिकरम् इति श्रुतं मया इति उक्तवती शूर्पणखा। सदा खादनचिन्तना एव भवत्याः इति वदन् ततः उत्थितवान् कराळकण्ठः। तदा हनूमान् वृक्षस्य शाखां कर्तयित्वा तयोः उपरि पातितवान्। अस्माकं पितरः आवयोः योजनां श्रुत्वा पुष्पवृष्टिं कुर्वन्तः सन्ति इति भाति इति उक्तवती शूर्पणखा। न पुष्पाणि पतितानि मूर्खे, पर्णानि पतन्ति सन्ति इति उक्तवान् कराळकण्ठः। पुष्पवृष्टिः वा पर्णवृष्टिः वा किं तेन, कार्यसिद्धये शीघ्रं गच्छावतावत् इति वदन्ती शूर्पणखा कराळकण्ठस्य हस्तं गृहीतवती। उभौ अपि यदा ततः प्रस्थितवन्तौ तदा हनूमान् स्वस्य पुच्छं दीर्घीकृत्य तयोः पुरतः पातितवान्। अहो महासर्पः इति भीत्या उक्तवान् कराळकण्ठः। शूर्पणखा पुच्छं परीक्ष्यादृष्ट्या मूर्ख, हनूमतः पुच्छम् एतत्, आवयोः वधार्थं प्रेषितः यमपाशः एषः इति भीत्या वदन्ती आक्रन्दनं कृतवती शूर्पणखा। अये अविवेकिनि, भवत्याः भ्रान्तिः। हनूमान् दूरे कुत्रापि तपः कुर्वन् अस्ति, तस्य अत्र उपस्थितिः कथं भवेत्? व्यर्थः भ्रमः भवत्याः इति उक्तवान् कराळकण्ठः। अहं तत् पुच्छं सम्यक् स्मरामि। लङ्कादाहस्य कारणम् एतत् एव पुच्छम् इति उक्तवती कम्पमाना शूर्पणखा। एतत् श्रुत्वा कराळकण्ठः तत् पलायनार्थम् उद्युक्तः। अये भीरो, माम् अत्रैव परित्यज्य गन्तुम् इच्छति वा भवान् इति वदन्ती शूर्पणखा कराळकण्ठस्य हस्तं दृढं गृहीतवती। वृक्षात् अवतीर्णः हनूमान् घोरं रूपं धृत्वा तयोः पुरतः प्रत्यक्षः अभवत्। तदा तौ राक्षसौ कीचकुर्वन्तौ ततः धावितुम् उद्युक्तौ। एतेन क्रुद्धः हनूमान् पार्श्वस्थं पर्वतशिखरम् उन्नीय तयोः उपरि पातितवान्। पर्वतस्य अधः स्थितौ तौ तत्रैव प्राणैः वियुक्तौ जातौ। एवं शत्रुशेषस्य निर्मूलात् सन्तुष्टः हनूमान् सिंहगर्जनेन अरण्ये प्रतिध्वनिम् उत्पादयन् आकाशमार्गम् आश्रित्य मणिपुरम् उद्दिश्य निर्गतवान्। हनूमान् आकाशमार्गेण गच्छन् वनानि पर्वतान् च अतिक्रम्य गङ्गानदीं चापि अतिक्रम्य मणिपुरराज्यपरिसरं प्राप्तवान्। तावता मणिपुरस्य राजधान्याः परिसरे आकाशे काचित् विद्युत्सदृशी कान्तिः महाध्वनिम् उत्पाद्य वेगेन गच्छन्ती हनुमता दृष्टा। हनुमान् अपि विद्युद्वेगम् आश्रित्य तां कान्तिम् अनुसृतवान्। अनुवर्तते।